ॐ श्रीमात्रे नमः श्रीदुर्गाष्टोत्तरशतनामावलिः ॐ दुर्गायै नमः ॐ शिवायै नमः ॐ महालक्ष्म्यै नमः ॐ महागौर्यै नमः ॐ चण्डिकायै नमः सर्वज्ञायै नमः ॐ सर्वालोकेशायै नमः ॐ सर्वकर्मफलप्रदायै नमः ॐ सर्वतीर्थमयै नमः ॐ पुण्याय नमः ॐ देवयोनये नमः आयो निजायी नमः ओम भूमिजायी नमः ओम निरगुणायी नमः ओम आधार शक्तियाँ नमः ओम अनिश्वर याँ नमः ओम निरगुणायी नमः ओम निरहंग सर्वगर्वविमर्दिन्यै नमः ॐ सर्वलोकप्रियायै नमः ॐ वाण्यै नमः ॐ सर्वविद्याधिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्रे नमः वनीषाय नमः ॐ विन्ध्यवासिन्यै नमः ॐ तेजोवत्यै नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रभायै नमः ॐ देवताय नमः ॐ वह्निरूपाय नमः ओम सतेजसे नमः ॐ वर्णरूपिण्यै नमः ॐ गुणाश्रयायै नमः ॐ गुणमध्यायै नमः ॐ गुणत्रयविवर्जितायै नमः ॐ कर्मज्ञानप्रदायै नमः न्ताय नमः ॐ सर्वसंहरकारिण्यै नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः ॐ कामाक्ष्यै नमः कामसंहर्त्यै नमः ॐ कामक्रोधविवर्जितायै नमः ॐ शाकर्यै नमः ॐ शाम्भव्यै नमः ॐ शान्तायै नमः ॐ चन्द्रसूर्याग्निलोचनायै नमः सुजयायै नमः ॐ जयभूमिष्ठाय नमः ॐ जाह्नव्यै नमः ॐ जनपूजितायै नमः ॐ शास्त्र्यै नमः ॐ शास्त्रमयै नमः ॐ नित्यायै नमः शुभायै नमः ॐ चन्द्रार्धमस्तकायै नमः ॐ भारत्यै नमः ॐ भ्रामर्यै नमः ॐ कल्पायै नमः ॐ कराळ्यै नमः ॐ कृष्णपिङ्गलाय नमः ॐ ्राह्म्यै नमः ॐ नारायण्यै नमः ॐ रौद्र्यै नमः ॐ चन्द्रामृतपरिसृताय नमः ॐ ज्येष्ठाय नमः ॐ इन्दिराय नमः ॐ महा जगत्सृष्ट्यधिकारिण्यै नमः ॐ ब्रह्माण्डकोटिसंस्थानाय नमः ॐ कामिन्यै नमः ॐ कमलालयायै नमः ॐ कात्यायन्यै नमः ॐ कलातीतायै नमः ॐ कालसंहरकारिण्यै नमः ॐ योगनिष्ठायै नमः ॐ योगिगम्याय नमः ॐ योगिध्येयायै नमः ॐ तपस्विन्य य नमः ॐ भूतात्मिकायै नमः ॐ भूतमात्रे नमः ॐ भूतेश्यै नमः ॐ भूतधारिण्यै नमः ॐ स्वधायै नमः ॐ नारीमध्यगतायै नमः ॐ षडाधाराधिवर्धिन्यै नमः ॐ शुभवायै नमः ॐ शुभ्रायै नमः ॐ सूक्ष्मायै नमः ॐ मात्रायै नमः ॐ निरालसायै नमः ॐ निम्नगायै नमः ॐ नीलसङ्काशाय नमः ॐ नित्यानन्दायै नमः ॐ हरायै नमः ॐ परायै नमः ॐ सर्वज्ञानप्रदायै नमः ॐ अनन्तायै नमः ॐ सत्यायै नमः ఓం దుర్లభ నమః నమ సరస్వత్యై నమ ఓం సర్వాభీష్టప్రదాయ్యై నమః ఇది శ్రీ దుర్గాష్టోత్తర శతనామావళి సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ దుర్గాదేవి అయిన మహాని కామెంట్ చేయండి